ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं गीतायाः 14 पठामः। 14 18 श्लोकः अस्माभिः पठितः। सत्त्वगुणस्थाः कुत्र गच्छन्ति, मध्ये रजोगुणस्थाः सत्त्वस्थाः इत्युक्ते सत्त्वे गुणस्थिताः इत्युक्ते ये सत्त्वगुणवन्तः इति। ये जनाः सत्त्वगुणवन्तः तेषाम् ऊर्ध्वलोकाः कीदृशाः भवन्ति। ये जनाः रजोगुण संयुक्ताः सन्ति तेषाम् ऊर्ध्वलोकगतिः कथं वर्तते। ऊर्ध्वलोकः इत्युक्ते मरणानन्तरं कीदृशान् लोकान् प्राप्नुवन्ति इति। ऊर्ध्वलोकाः इत्युक्ते स्वर्गः, किं भूः भुवः सुवः महः इत्यादि स्वर्गलोकाः वर्णिताः खलु अस्माकं पुराणेषु। पुराणेषु सत्यलोकमिति वर्णितं, यमलोकमिति वर्णितं, वरुणलोक इति वर्णितः इत्येवम् अनेके लोकाः तत्र वर्णिताः। कीदृशाः जनाः कीदृशान् लोकान् गच्छन्ति इति। पुण्यकर्मसु अपि बहुविधानि कर्माणि सन्ति खलु। पुण्यकर्माण्यपि बहुविधानि कर्माणि सन्ति। कर्मणां तेषां तेषां कर्मणाम् अनुसारेण तेषां तेषां बुद्ध्यनुसारेण सत्त्वगुणवान् चेत् सत्त्वगुणयुक्तान् लोकान् एव गच्छति। अथवा रजोगुणवान् पुण्यकर्माणि कृतवान् सः तादृशान् लोकान् एव गच्छति, स्वर्गादिलोकान् गच्छति। एवमेव मनुष्यलोकान् एव केचित् अनेके जनाः प्राप्नुवन्ति। पुण्यपाप मिश्रितं कर्म यदा करोति मनुष्यः तदा मनुष्यजन्म प्राप्नोति। अधमकर्माणि अथवा नीचकर्माणि तेषां बाहुल्यं वर्तते चेत् अधोलोकान् गच्छति, इत्युक्ते पश्वादिजन्म प्राप्नोति इति 18 श्लोके तत्र अस्माभिः दृष्टमस्ति। इदानीं एतावत्पर्यन्तं किमुक्तम्। अध्यायस्य आरम्भ अस्मिन् अध्याये त्रयः विषयाः मुख्यरूपेण उक्ताः। पुरुषः प्रकृतिः इति द्वौ अपि परमेश्वरादीनौ। परमेश्वर इत्युक्ते न तु ईश्वर पार्वत्याः वर्ता, अपि तु परमेश्वरः इत्युक्ते ब्रह्म इति, निर्गुणं ब्रह्म इति। निर्गुणं ब्रह्म एव चेतनरूपेण जडरूपेण आविर्भवति अथवा दृश्यते इति अत्र विषयः। आविर्भवति इत्यपि न वक्तुं शक्नुमः, परन्तु दृश्यते इति वक्तुं शक्नुमः। एवम् अत्र क्षेत्रः क्षेत्रज्ञः अथवा पुरुषः प्रकृतिः पुरुषः द्वौ अपि ईश्वराधीनौ इति प्रप्रथमम् आरम्भश्लोकेषु उक्तम्। अनन्तरं के गुणाः, कीदृशाः गुणाः, तेषाम् आविर्भावः अथवा तेषां प्रकटनम् अस्माकं शरीरेषु, अस्माकम् इत्युक्ते न केवलं मनुष्याणां शरीरेषु अपि तु जन्तूनां सर्वेषां शरीरेषु कथं भवति, कथं तेषां चिह्नानि भवन्ति। चिह्नानि इत्युक्ते इण्डिकेशन्स् आर् सिम्टम्स् अथवा इण्डिकेशन्स् इति उत्तमः उचितः शब्दः। तेषां चिह्नानि कथं भवन्ति इत्यपि वर्णितम्। एवमेव गुणाः बन्धकाः इत्यपि वर्णितम्। गुणाः बन्धकाः कथं बन्धकाः इत्युक्ते गुणानां कारणेन वयं कर्माणि कुर्मः। अहं सत्त्वगुणवान् इति चिन्तयतु, अहं किमपि कर्म करोमि, किमपि कर्म करणीयम् इति उत्तमं कर्म करोमि, किमपि दानं वा किमपि ग्रन्थपठनम् अध्यापनादिकं वा यत्किञ्चित् पुण्यं भविष्यति एव। परन्तु पुण्यस्य अनुभवार्थं पुनः जन्म प्रापणीयं भवति, प्राप्तव्यं भवति। एवमेव रजोगुणयुक्ताः ते अपि पुनर्जन्म प्राप्नुवन्ति। कथम् एवं भवति चेत् कथम् अस्माकं मोक्षः इत्युक्ते जन्ममरणचक्रात् मोक्षणमेव मोक्षः खलु। मोक्षः इत्युक्ते कुत्रचित् स्थानं नास्ति, आकाशे कुत्रचित् स्थानं नास्ति। स्वर्गलोकः इत्युक्ते पुराणानुसारेण किमपि स्थानं, पुराणानुसारेण। परन्तु वेदान्तानुसारेण स्थानं नास्ति। वेदान्तशास्त्रानुसारेण स्थानं न भवति, अपि तु एक अनुभवस्थितिः, अर्थात् लिङ्गशरीरः तस्यां स्थितौ वर्तते, आनन्दरूपेण वर्तते। स एव सत्यलोकः। कुत्रचित् अन्यस्मिन् लोके वर्तते। अन्यस्मिन् लोके इत्युक्ते सार्ट् आफ् मेण्टल् स्टेट् इति, तादृशी मानसिकस्थितिः इति वेदान्तशास्त्रप्रकारेण।
लोकाः इति लोकानां वर्णनं पुराणेषु वयं पश्यामः। पुराणदृष्टिः अन्या भवति, शास्त्रीयदृष्ट्या अथवा वेदान्तदृष्टिः अन्या भवति। वेदान्तदृष्ट्या एव अस्माभिः एतान् विषयान् एते विषयाः अस्माभिः एते विषयाः ज्ञातव्याः भवन्ति। एवम् अनन्तरश्लोके अनन्तर इतः आरभ्य अध्यायपरिसमाप्तिपर्यन्तं गुणेभ्यः मोक्षणं कथं, मनुष्यः किं कृत्वा अथवा साधकः किम् अनुष्ठाय गुणेभ्यः मोक्षं प्राप्नोति, गुणेभ्यः किं निवृत्तिमिति वा मोक्षणं वा, गुणबन्धेभ्यः गुण गुण गुणेभ्यः गुणेभ्यः न गुणबन्धेभ्यः मोक्षणं कथं प्राप्नोति इति अग्रिमश्लोकेषु वयं द्रक्ष्यामः। अग्रिमश्लोके इत्युक्ते एकोनविंशतितमः श्लोकादारभ्य श्रीनिवास कृपया पठतु। तथैव आचार्य। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। इदानीं किं करणीयं, गुणेभ्यः मोक्षं प्राप्तुं किं करणीयम् इत्युक्ते केवलं किमपि ज्ञातव्यमेव, किमपि कर्म न करणीयं, तत्र किमपि कर्तव्यं कर्म नास्ति, केवलं ज्ञातव्यं वर्तते। अत्र किं वदति श्रीकृष्णः, यदा द्रष्टा अनुपश्यति, अनुपश्यति इत्युक्ते पश्यति इत्युक्ते जानाति इति। यदा मनुष्यः ज्ञानं प्राप्नोति, सम्यक् ज्ञानं प्राप्नोति इति। इदानीं शब्दान् पश्यामः, पदविभागं पश्यामः। न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति इति। यदा द्रष्टा इत्युक्ते ज्ञानी गुणेभ्यः अन्यं कर्तारं न पश्यति, गुणेभ्यः अन्यं कर्तारं न पश्यति इत्युक्ते गुणाः एव कर्ता इति, अथवा कर्तारः। गुणाः एव कर्ता अथवा कर्तारः। गुणाः कर्तारः इत्युक्ते किम्, कस्य कर्तारः, अस्माकं शरीरेण अथवा शरीरैः अस्माकमिति इति बहुवचनशब्दः खलु। अस्माकं शरीरैः क्रियमाणानि कर्माणि सर्वाण्यपि कैः, तेषां कर्ता कः इत्युक्ते अस्माकं गुणाः एव इति। न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति, यदा द्रष्टा एवं पश्यति, किं गुणेभ्यः अन्यं कर्तारं न पश्यति, अर्थात् गुणाः एव कर्ता इति पश्यति। अनन्तरं किं भवति तस्य, गुणेभ्यः च परं वेत्ति। प्रथमं गुणाः एव कर्ता इति पश्यति, अनन्तरं गुणेभ्यः परं किमपि वर्तते, गुणेभ्यः परम् आत्मा इति कश्चन किमपि वर्तते, अथवा परं ब्रह्म, निर्गुणं ब्रह्म। गुणाः इति बन्धक, निर्गुणं ब्रह्म यदा यदा जानाति, यदा जानाति इत्येव। शास्त्र आचार्य उपदेशवशात् तथैव वैराग्यस्य अभ्यासवशात्, न केवलं शास्त्रज्ञानं मोक्षाय अलम् इति ज्ञातं खलु अस्माभिः। मोक्षाय न केवलं शास्त्रज्ञानम् अलम्, परन्तु चित्तशुद्धिः अपेक्षिता अस्ति। चित्तशुद्धिः, वैराग्याभ्यासः एतानि सर्वाण्यपि आवश्यकानि एव। पक्षद्वयं यथा पक्षीगणः उदाहरणं मया बहुवारं दत्तं खलु, मया न दत्तं, परन्तु शङ्कराचार्याणां श्लोकः एव, विवेकचूडामण्याः श्लोकः एव। एवं यदा द्रष्टा अनुपश्यति गुणेभ्यः च परं वेत्ति मद्भावं, मद्भावमिति एक एव शब्दः, सः अधिगच्छति। मद्भावम् अधिगच्छति इत्युक्ते सः ब्रह्मवित् ब्रह्मैव भवति। एवमेव जीवन्नेव, अत्र जीवन्मुक्तस्य विषयः अयं श्लोकः, जीवन्मुक्तस्य विषयः अस्माभिः मननयोग्यश्लोकः। भगवद्गीतायाम् अनेके श्लोकाः एवं सन्ति खलु, मननयोग्याः श्लोकाः। एकं श्लोकं स्वीकृत्य तं श्लोकं सम्यक् अवगम्य सम्यक् बुद्धौ स्थापयित्वा प्रातरारभ्य रात्रिपर्यन्तं तदेव तस्मिन्नेव विषये चिन्तनं करणीयम्। एवमेव वाक् द टाक् इति रूपेण एवमेव व्यवहर्तव्यम्। एवमेव व्यवहरामः चेत् स एव उत्तमः मार्गः भगवद्गीतायाः पठने। भगवद्गीतायाः पठनं नाम तूष्णीं ग्रन्थस्य स्वीकरणम्, अनन्तरं च पारायणं केचित् जनाः कुर्वन्ति,
तदपि ओके तदपि अङ्गीकृतमेव परन्तु न केवलं पारायणमपि तु अर्थज्ञानमस्ति न केवलम् अर्थज्ञानम् अपि तु अनुष्ठानम् अपि आवश्यकम् अनुष्ठानम् इत्युक्ते एतादृशान् श्लोकान् स्वीकृत्य एकमेव श्लोकं स्वीकृत्य एकस्मिन् दिने प्रातःकाले एकमेव श्लोकं स्वीकृत्य तस्य श्लोकस्य अर्थं मनसि सम्यक् स्थापयित्वा एवमेव आदिनम् एवमेव व्यवहरामि इति यदि वयं प्रयत्नं कुर्मः चेदपि मनः इतस्ततः अस्मान् कर्षति अस्माकम् इन्द्रियाणि इतस्ततः इन्द्रियाणि हयान् आहुः इति उक्तं खलु श्रीकृष्णेन इन्द्रियाणि अस्मान् वायुर्नवमिवाम्भसि इवाम्भसि अस्मान् नयन्ति परन्तु प्रयत्नेन यदि प्रयत्नेन वयम् इन्द्रियाणि वशं कर्तुम् अथवा वशीकर्तुं प्रयत्नं कुर्मः तदा शनैः वशीभवन्ति अर्थः अस्य श्लोकस्य अर्थस्य अनुसारेण एव वयं व्यवहर्तुं शक्नुमः एवमेव शनैः अस्माकं चित्तशुद्धिः भवति वैराग्य वृद्धिः अपि भवति इति आचार्याणां वचनम् एवम् अत्र इदानीं पश्यामः न अन्यं गुणेभ्यः कर्तारं गुणानाम् एव कर्तृत्वमपि गुणानामेव भोक्तृत्वं गुणानामेव किं कर्तृत्वं भोक्तृत्वं द्वौ अपि गुणानामेव चेत् अहं कः इत्युक्ते अहं निर्गुणं ब्रह्म अहं निर्गुणम् आत्मा इति अस्ति कर्ता कः इति अस्माकं मनसि प्रश्नः उदेति खलु अहमेव सर्वाणि कर्माणि करोमि तदा कर्ता कः इत्युक्ते देहेन्द्रियसङ्घातः एव कर्ता इति कर्ता देहेन्द्रियादयः कर्ता इव देहेन्द्रियादयः एव कर्ता अहम् इत्युक्ते अहं तु निर्गुणं ब्रह्म इति सर्वाण्यपि देहेन्द्रियादयः सर्वाण्यपि दृश्यानि एव देहेन्द्रियादयः सर्वाण्यपि दृश्यानि एव अहं दृश्यं नास्मि अहं द्रष्टा दृश्यं नास्मि देहेन्द्रियादीनि कर्माणि कुर्वन्ति इत्येव वयं अस्माभिः चिन्तनीयमस्ति भोक्तृत्वं कथमस्ति भोक्तृत्वं कस्य इत्युक्ते भोक्तृत्वमपि गुणानामेव भोक्तृत्वम् इदानीं यदि वयम् अत्र शङ्करानन्दीयव्याख्या अत्यन्तम् उत्तममस्ति तस्य शङ्कराचार्याणां व्याख्या भाष्यं लघुभाष्यमेव वर्तते शङ्कराचार्याणां न अन्यं कार्यकरणविषयाकारपरिणतेभ्यः इति शङ्कराचार्याः लिखन्ति अत्यन्तं लघुवाक्यं परन्तु एतत् वाक्यं स्वीकृत्य अन्ये व्याख्याकाराः अत्यन्तं विस्तृतेन उक्तवन्तः विषयाकारपरिणतेभ्यः इति गुणेभ्यः गुणाः कीदृशाः इत्युक्ते कार्यरूपेण परिणताः कारणरूपेण परिणताः इति करण विषय कार्याणि करणमित्युक्ते अस्माकम् इन्द्रियाणि विषयाः इत्युक्ते बाह्यविषयाः इत्युक्ते त्रयाणां गुणानां मिश्रणवशादेव त्रयाणां गुणानां किं मिश्रणवशादेव एते बाह्यविषयाः सन्ति एवमेव अस्माकम् इन्द्रियाणि कथम् उत्पन्नानि इत्युक्ते अस्माकम् इन्द्रियाणि सर्वाण्यपि गुणानां तत्र पञ्चभूतानां सात्विकांशेभ्यः सत्त्वगुण अंशेभ्यः एव सात्विकांशेभ्यः एव अस्माकं मनः इन्द्रियाणि च उत्पन्नानि एवं गुणेभ्यः एव गुणानां परिणामाः एव एते सर्वे स्थूलशरीरमपि गुणानां परिणामः एव लिङ्गदेहः इत्युक्ते अस्माकं मनः इन्द्रियाणि इति अस्माकम् इन्द्रियाणि सर्वाण्यपि सात्विकांशेभ्यः मनः अपि कलेक्टिव् सर्वेषाम् इन्द्रियभूतानां सात्विकांशेभ्यः मनः निर्मितमस्ति एवमेव मनः इत्युक्ते किम् कामः संकल्पः विचिकित्सा धृतिः अधृतिः इत्यादीनि सर्वाण्यपि मनः एव इति बृहदारण्यकवाक्यं वर्तते खलु कामः कामवशादेव अस्माकं क्रोधः आगच्छति कामः क्रोधः लोभः मोहः इत्यादि सर्वे गुणाः अपि चित्तगुणाः न चित्तवृत्तयः कामः इति काचित् चित्तवृत्तिः अस्माकं मनसि इट् इस् अ थाट् एवमेव संकल्पः मया एतत् करणीयम् इति संकल्पः विचिकित्सा इदं वा अन्यत् वा इति विचिकित्सा कामः संकल्पः विचिकित्सा धृतिः मनसः धैर्यम् अधृतिः मनसः अधैर्यम् ह्रीः धीः भीः इत्यादि सर्वं मन एव इति अत्र वाक्यं वर्तते एवमेव अत्र कर्तृत्वं स्थूलदेहस्य
तदनन्तरञ्च कारयितृत्वम् अत्र शङ्करानन्द भाष्य व्याख्यां पठामि अत्यन्तं सुन्दरं व्याख्या वर्तते इदानीं यदा इदानीं न यदा गुणेभ्यः गुणेभ्यश्च परं वेत्ति इत्यादि विषये किं लिखन्ति ते गुणेभ्यः पदं व्यतिरिक्तं कर्तारं न अनुपश्यति सर्वेषामपि कर्मणां कर्तारं देहे न अनुपश्यति ते लिखन्ति तत्तत् कर्म निष्पत्ति उत्तरक्षण एव तत्तत् कर्म कर्तारं देहेन्द्रियादिकमेव अवगच्छति उदाहरणतया अहं किमपि कर्म करोमि कर्म निष्पत्त्यनन्तरमेव कर्मकरणानन्तरमेव तस्मिन्नेव समये अहम् एवं भावयामि अहं न करोमि मम इन्द्रियाणि कुर्वन्ति मम इन्द्रियाणि एतानि कर्माणि कुर्वन्ति एते लिखन्ति चक्षुरेव पश्यति श्रोत्रमेव शृणोति मन एव मनुते बुद्धिरेव विजानाति मम मनः इन्द्रियाणि बुद्धि इत्यादीनि सर्वाण्येव वाक् एव वदति न अहम् अहं तु अनिन्द्रियः अहं तु अनिन्द्रियः इति इति आत्मानम् अकर्तारमेव पश्यति अकर्तारमेव पश्यति अकर्ता अहम् अकर्ता इति पश्यति पुनः लिखन्ति गजारूढः गजस्यैव गमनं पश्यति न तु आत्मनः गजारूढः कश्चित् गजस्य उपरि आरूढः इदानीन्तनकाले गजाः न सन्ति गजारूढाः गजारूढाः कुत्रचित् न दृश्यन्ते तमिळ्देशे देवालयानां पुरतः गजाः दृश्यन्ते यदि अस्माभिः गजारोहणं करणीयं चेत् तत्र गन्तव्यं भवति गजारूढः गजस्यैव गमनं पश्यति अहं गच्छामि इति न गजस्यैव गमनं पश्यति खलु इदानीन्तनकाले कार्यानेन कश्चित् कार्यानं कार् चालयति कार् चलति इत्येव कार् एव चलति इति सः जानाति एव एवमेव अस्माकं शरीरम् इत्युक्ते अस्माकं कार् इव अस्माकम् इन्द्रियाणि इत्युक्ते अस्माकं कार् इव गेर् इव पेडल् इव इत्यादि एवं गजारूढः गजस्यैव गमनं पश्यति एवं पश्यति एवमेव कर्तृत्वं किं गुणानामेव कर्तृत्वम् एवमेव सत्त्वादिगुणकार्याणाम् अविद्या कामादीनां कामकारयितृत्वम् अस्माकं वयं कर्माणि कुर्मः कर्ता इत्युक्ते वयम् इत्युक्ते अस्माकं देहेन्द्रियसङ्घातः कर्ता पुनः कारयिता कः मनः कारयिता मनसि एव अस्माकं कामः क्रोधः इत्यादीनि कर्माणि सन्ति खलु क्रोधवशात् कुत्रचित् गत्वा कस्यापि हानिः करणीया मया इति मया चिन्तनं कृत्वा कर्म करोमि इदानीं मया इत्युक्ते देहविषये वदामि तदानीं कारयिता कः कारयिता इत्युक्ते मम अविद्या एव अविद्या कामः क्रोधः एतेषां वशात् एव अहं कर्माणि करोमि एवम् अर्थात् कारयितृत्वं अविद्य मनसः भोक्तृत्वमपि मनसः एव मम कार्ये मम कर्मणां फलं किमपि प्राप्नोति अहं कस्यापि हानिं कर्तुं गच्छामि ममैव हानिः भवति इति चिन्तयतु तदानीं भोक्ता कः भोक्ता अपि मनः एव भोक्ताः अपि मनः एव तदेव चिन्तां प्राप्नोति दुःखं प्राप्नोति चिन्ताम् इति न चिन्ता इति न्यूट्रल् शब्दः संस्कृतभाषायां खेदं प्राप्नोति दुःखं प्राप्नोति एवं मनः अर्थात् लिङ्गशरीर एव कारयिता भोक्ता अपि यदि मम अहं सम्यक् भोजनं करोमि सुष्ठु भोजनं करोमि सम्यक् इत्युक्ते न केवलं सुष्ठु भोजनम् अपि तु स्वादिष्टं वस्तु मम पुरतः वर्तते स्वादिष्टं वस्तु किञ्चित् खादितवान् अस्मि मम मनसि सन्तोषः जायते एवं सम्यक् जिलेबी वर्तते चेत् जिलेबी स्वीकृत्य मनः सन्तोषं प्राप्नोति तदानीं भोक्ता कः इन्द्रियाण्येव इन्द्रियाणि न मम मनः एव सुखस्य दुःखस्यापि भोक्ता अहं तु निर्गुणः अहं तु मयि निर्गुणः मयि कर्तृत्वं नास्ति भोक्तृत्वं नास्ति इति यदा द्रष्टा अनुपश्यति द्रष्टा इत्युक्ते यः सम्यक् दर्शनं प्राप्तवान् स एव द्रष्टा सम्यक् द्रष्टा इत्युक्ते सम्यक् दर्शनं प्राप्तवान् स एव अनुपश्यति इत्युक्ते अनुपश्यति अनु इत्युक्ते पश्चात् इति कस्य पश्चात् इत्युक्ते कस्य अनन्तरम् इत्युक्ते शास्त्र आचार्य बोधानन्तरम्
एवमेव वैराग्याभ्यासानन्तरम् एवं जानाति जानाति इत्युक्ते अनुभवति इति गुणेभ्यश्च परं गुणव्यापाराणां सर्वेषाम् अथवा गुणकर्मणां सर्वेषामपि साक्षी चैतन्यं वर्तते खलु साक्षी इति चैतन्यं वर्तते यथा सूर्यस्य आलोकः सर्वेषाम् उपरि पतति अनेके सर्वे जनाः प्रपञ्चे सर्वे जनाः अनेकानि कर्माणि कुर्वन्ति परन्तु तेषां कर्मभिः सूर्यस्य प्रकाशः न लिप्यते सूर्यस्य प्रकाशः तेषां कर्मभिः न लिप्यते पुण्यस्य कर्म पुण्यकर्माणि कुर्वन्ति पुण्यकर्मणः अपि लेपः नास्ति पापकर्मणः अपि लेपः सूर्य कान्तौ भवति कान्तौ न कान्त्यां सूर्यकान्त्यां न भवति एवं सः एवं वेत्ति चेत् मद्भावं मम भावः इत्युक्ते मम स्वरूपमेव सः अर्थात् ब्रह्मात्मभावः ब्रह्मभावः अधिगच्छति अर्थात् प्राप्नोति अधिगच्छति इत्युक्ते प्राप्नोति तत्र प्रापणम् इत्युक्ते वस्तु इव न ज्ञात्वा एव ज्ञानस्य प्रागपि सः ब्रह्मैव परन्तु सः न जानाति अहं किमपि सुब्बाराव् रामाराव् इति जानाति परन्तु ज्ञानप्राप्त्यनन्तरं न अहं सुब्बाराव् नास्मि अहं समदर्राव् नास्मि अहं विशुद्धब्रह्म परमात्मा इति सः जानाति एवम् एवम् अत्र यद्यपि शङ्कराचार्याणां भाष्यं सूक्ष्मरूपेण वर्तते अन्ये व्याख्याकाराः अपि अस्माभिः द्रष्टव्याः शङ्करानन्दव्याख्या अस्मिन् सन्दर्भे कुत्र बहुषु सन्दर्भेषु अत्यन्तं सुन्दरं भवति सुन्दरा भवति सुन्दरी व्याख्या भवति अनन्तरश्लोकं पठतु श्रीनिवास सुन्दरे सुन्दरं काव्यं सुन्दरे सुन्दरः कपिः सुन्दरे सुन्दरी नारी इति सुन्दरा व्याख्या अपि प्रायः वक्तुं शक्नुमः इति मन्ये परन्तु अस्तु अनन्तरश्लोकं पठतु श्रीनिवास गुणान् एतान् अतीत्य त्रीन् गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। उत्तमम् गुणान् एतान् अतीत्य त्रीन् देही देहसमुद्भवान् इति एक एव शब्दः समासः देहसमुद्भवान् देहसमुद्भवः देहसमुद्भवाः देहसमुद्भवान् इति द्वितीय बहुवचनं देहसमुद्भवान् अतीत्य जन्म जन्म मृत्युजरा दुःखैः इति एक एव शब्दः समासः जन्म मृत्युजरा दुःखैः इत्युक्ते जन्म च मृत्युश्च जरा च दुःखानि च इति तैः इति तैः विमुक्तः भवति तैः सर्वैरपि विमुक्तः भवति विमुक्तः अमृतम् अश्नुते अमृतम् अश्नुते अश्नुते इत्युक्ते प्राप्नोति गुणान् एतान् अतीत्य गुणाः बन्धकाः भवन्ति खलु अस्माकं बन्धकाः भवन्ति गुणानां कारणेन एव वयं कर्माणि कुर्मः अतः ते बध्नन्ति अस्मान् अतः गुणाः किम् अस्माभिः परिहरणीयाः भवन्ति गुणान् अतीत्य गन्तव्यं भवति गुणान् कथम् अतीत्य गच्छति मनुष्यः इति पुनः अग्रे वक्ष्यति परन्तु इदानीं गुणान् अतीत्य गच्छति चेत् किं भवति इदानीं श्रीकृष्णः वदति गुणान् एतान् अतीत्य अतीत्य इत्युक्ते अतिक्रम्य हैविंग गॉन बियॉन्ड इति अतिक्रम्य इति ल्यप् अतीत्य हैविंग गॉन बियॉन्ड अतिक्रम्य इति अर्थात् जीवन्नेव अतिक्रम्य न तु मरणानन्तरं जीवन्नेव अत्रापि जीवन्मुक्तस्य एव प्रसक्तिः जीवन्नेव अतिक्रम्य अत्र मधुसूदनाचार्याः लिखन्ति बाधित्वा इति लिखन्ति बाधित्वा बाध इति शब्दं वयं जानीमः बाध इति शब्दः बाध इति अर्थः कः बाध इत्युक्ते यः सर्प इव दृश्यते सः सर्पः नास्ति अपि तु किं रज्जुः इति यत् जगतिव दृश्यते तत् जगत् नास्ति ब्रह्मैव इति यदा रज्जुज्ञानानन्तरं सर्पज्ञानं बाध्यते इति वदामः रज्जुज्ञानानन्तरं यदा किमपि यत् अस्माकं पुरतः दृश्यते तत् सः सर्पः इति वयं चिन्तयामः परन्तु सम्यक् दृष्ट्या किं जानीमः सम्यक् दृष्ट्या ओ इयं रज्जुः एव इति जानीमः एवं रज्जुज्ञानेन सर्पः बाधितः सर्पज्ञानम् अथवा सर्पज्ञानं बाधितं भवति इति वदामः रज्जुज्ञानेन रज्जुज्ञानानन्तरं
सर्पज्ञानं बाधितं भवति। बाधितम् इत्युक्ते आङ्ग्लभाषायां नेगेटेड् इति वक्तुं शक्नुमः। नेगेटेड् इति एवम् अतीत्य एवमेव जगत् यदस्माकं पुरतः विश्वं विष्णुः इति, विश्वं विष्णुर्वषट्कारो इति तत्र शङ्कराचार्याणां व्याख्यानं पश्यामः चेत्, भाष्यं पश्यामः चेत् अत्यन्तं विस्तरेण व्याख्यां कृतवन्तः। विश्वं विष्णुः इति शब्द तस्मिन् सन्दर्भे अत्र विश्वमेव विष्णुः इति। एवं विश्वम् इति यत् दृश्यते तत् विष्णुः एव इति एवम् अतीत्य बाधित्वा अहं कर्ता, अहम् अकर्ता, गुणाः एव कर्ता इति ज्ञात्वा इति। अहम् अकर्ता, गुणाः एव कर्ता इति जानामि चेत् तदा गुणानाम् अतीतः गतवान् अस्मि अहम्। एवं गुणान् एतान् अतीत्य त्रीन् देही शब्दे अत्र ज्ञानी इति स्वीकर्तव्यः। देही इत्युक्ते सर्वे जनाः देहिनः एव। सर्वे गुणाः देहिनः एव, सर्वे जनाः देहिनः एव। परन्तु अत्र देही शब्देन ज्ञानी इति स्वीकरणीयं भवति। देहसमुद्भवान् देहसमुद्भवान् इत्युक्ते सामान्यतया वयं किं चिन्तयामः, देहसमुद्भवाः इति चिन्तयामः। एवं न। अत्र देहसमुद्भवान्, देहे गुणाः न उत्पन्नाः, गुणानां वशादेव देहः उत्पन्नः। गुणः देहसमुद्भवान् इत्युक्ते गुणाः देहात् न निष्पन्नाः खलु, गुणेभ्यः एव देहः निष्पन्नः। एवमेव अस्माभिः स्वीकरणीयमस्ति। अत्र शङ्कराचार्याः किं वदन्ति इत्युक्ते देहोत्पत्तिबीजभूतान् इति लिखन्ति। देहोत्पत्तिबीजभूतान्, देहस्य उत्पत्तेः बीजभूताः। अत्र नीलकण्ठव्याख्यायां विग्रहवाक्यमपि दत्तमस्ति। नीलकण्ठव्याख्यायाम् एकं निमेषम्। अमृतं स्मृते नीलकण्ठव्याख्या गुणातीत्यत्रेन् देहसमुद्भवान्। देहसमुद्भवान् इति शब्दस्य शङ्कराचार्याः किं लिखन्ति, देहोत्पत्तिबीजभूतान् इति लिखन्ति। नीलकण्ठस्य व्याख्यायां तत्र विग्रहवाक्यमपि दत्तमस्ति। किं, देहस्य समुद्भवः येभ्यः तान् इति। देहस्य समुद्भवः येभ्यः, देहस्य समुद्भवः इत्युक्ते उत्पत्तिः येभ्यः देहस्य समुद्भवः इत्युक्ते those from which bodies are formed iti, not those which are formed from they originate from the body, but those from which bodies are formed iti स्वीकरणीयम्। देहसमुद्भवान्, देहस्य समुद्भवः येभ्यः ते देहसमुद्भवाः इति। अथवा देहारम्भकाः इति शङ्करानन्द आचार्याः लिखन्ति। शङ्करानन्दानां व्याख्यायां देहारम्भकाः इत्युक्ते देहस्य आरम्भकाः, देहस्य आरम्भणे कारणानि इति। देहस्य आरम्भणे कारणानि कानि इत्युक्ते गुणाः एव। देहारम्भणकारकाः अथवा देहारम्भकाः के इत्युक्ते गुणाः एव। अथवा एवम् अत्र अस्मिन् सन्दर्भे देहसमुद्भवान् इत्युक्ते देहे समुद्भवः इति न स्वीकर्तव्यं, परन्तु देहारम्भकाः इति स्वीकरणीयः इति अत्र विषयः, मुख्यविषयः। देही देहसमुद्भवान्, तदानीं किं भवति, जन्म मृत्यु। देहारम्भकाः इति जानन्ति खलु, वयं सर्वे जानीमः। कथं, त्रिगुणेभ्यः एव पञ्चतन्मात्राणि जातानि, पञ्चतन्मात्राणि एव पञ्चमहाभूतानि भवन्ति। तेभ्यः एव अस्माकं शरीरम्, इन्द्रियाणि सर्वाण्यपि तेभ्यः एव, बाह्यविषयाण्यपि तेभ्यः एव। एवं वयं जानीमः, देहारम्भकाः एवं गुणाः एव देहारम्भकाः भवन्ति। तेभ्यः एव रागद्वेषादयः अपि, मनसः धर्माः अपि तेभ्यः एव। एवं देही देहसमुद्भवान्, देहस्य देहारम्भकान् इति ज्ञात्वा जन्म मृत्युजरा दुःखैः, जन्म च मृत्युश्च जरा इत्युक्ते जेरियाट्री, ओल्ड एज जेरियाट्री, जरा किं काग्नेट् वर्ड्स्, जन्म इत्यपि जन्म जेनेटिक्स्, तदपि मृत्यु मार्टल् मरण, तत्रापि काग्नेट् शब्दः एव। जन्म मृत्यु जरा दुःख इति शब्दस्य काग्नेट् शब्दः वर्तते वा न जानामि। दुःखानि एतानि सर्वाण्यपि दुःखानि कीदृशानि, आध्यात्मिक आधिदैविक
अधिभौतिक दुःखानि सन्ति खलु तापत्रयम् इति वदामः। तापत्रयम् इत्युक्ते अधिदैविक आध्यात्मिक अधिभौतिक इति रूपेण दुःखानि बहुविधानि भवन्ति। एवं बहुविधानि दुःखानि भवन्ति, तैः सर्वैरपि विमुक्तः भवति। तानि दुःखानि सर्वाण्यपि शरीराय सूक्ष्मशरीराय एव स्थूलशरीराय केचन दुःखाः कानिचन दुःखानि भवन्ति। लिङ्गशरीरस्य बहूनि दुःखानि भवन्ति। स्थूलशरीरस्य अपेक्षया लिङ्गशरीरस्य एव दुःखं वा सुखं वा बहुलं भवति, बाहुल्येन भवन्ति। एवं जन्ममृत्युजरा दुःखैः विमुक्तः एवं अमृतम् अश्नुते। अमृतम् इत्युक्ते अमृतम् इत्युक्ते अहं मरणशीलः नास्मि। देह एव मरणशीलः, अहं मरणशीलः नास्मि, अहम् आत्मा अजरः अमरः इति जानाति। यदा सः एवं जानाति सः अमृतो भवति। यदा अहं जानामि मम स्वरूपं नित्यशुद्धबुद्धमुक्तस्वरूपम् इति यदा अहं जानामि तदानीम् अमृत एव भवामि इति। विमुक्तः अमृतम् अर्थात् मद्भावम् अश्नुते। अत्र शङ्कराचार्याः किं लिखन्ति? जीवन्नेव विमुक्तः सन् विद्वान् इत्युक्ते न केवलं शास्त्रपण्डितः अपि तु आत्मज्ञानी इति। विद्वान् शब्देन अत्र बहुषु प्रदेशेषु अथवा बाहुल्येन अनेकेषु प्रदेशेषु विद्वान् शब्देन किं ज्ञातव्यम् इत्युक्ते विद्वान् इत्युक्ते ज्ञानी, आत्मज्ञानी इत्येव ज्ञातव्यम्। आत्मज्ञानी किं भवति? गुणान् अतीत्य जीवन्नेव गुणान् अतीत्य अमृतमश्नुते इति अत्र शङ्कराचार्याः लिखन्ति। मद्भावम् अधिगच्छति इत्युक्ते जीव ब्रह्मवित् ब्रह्मैव भवति रूपेण ब्रह्मैव भवति इति। एवम् अत एव वयम् अस्माभिः किं ज्ञानं वर्तते? अस्माकं मनः एव कर्माणि करोति, कारयति। अस्माकं मनः एव कर्माणि कारयति, शरीरं करोति। अत एव अस्माकं सन्ध्यावन्दनसमये अपि वयं वदामः कामोकाश्यन् नमो नमः, मन्युरकाश्यन् नमो नमः इति। मम मन्युरेव कारयिता, मम कामः एव कारयिता इति नमस्कारं वदामि। हे काम एवं न कारय इति। एवं मत्तः दूरं गच्छ, त्वम् एवमेव एतादृशकर्माणि न मा कारय। एवमेव मन्युः इत्युक्ते हैङ्गर्, क्रोधः। मन्युरकार्षि नमो नमः, तत्रापि नमः नमस्कृत्य हे मन्यो मम समीपं मा गच्छ इति जितक्रोधः इति एवमेव वदन्ति। श्रीरामम् अधिकृत्य रामायणे श्रीमद् रामायणे जितक्रोधः इति शब्दं पश्यामः। जितक्रोधः इत्युक्ते क्रोधः कदापि न भवति। कदाचित् राक्षसानां हननसमये क्रोधम् आहारयामास इति वाल्मीकिः लिखति। क्रोधम् आहारयामास इत्युक्ते he invites krodha on him, he deliberately assumes that thing. अन्यथा जितक्रोधः एव इति। एवम् इदानीं समयः अतीतः, तर्हि श्लोकद्वयमेव अलम् अद्य। अनन्तरश्लोकेषु इदानीं श्रीकृष्णः अस्मिन् श्लोके किम् उक्तवान्? जन्ममृत्युजरा दुःखैः विमुक्तः अमृतमश्नुते इति लिखितवान् खलु। अत्र अर्जुनः किञ्चित् प्रश्नबीजं प्राप्तवान्। प्रश्नबीजम् इत्युक्ते किमपि प्रष्टुं कारणम् अत्र वर्तते। गुणान् अतीत्य अमृतम् अश्नुते इति श्रीकृष्णः उक्तवान्। कथम् अतीत्य गच्छति इति प्रश्नः उदेति खलु। गुणान् अतीत्य एवं करोति चेत् त्वं मोक्षं प्राप्नोषि इति वदति। किं करणीयं, कथं करणीयं, कैः लिङ्गैः इति बीजः उत्पन्नः। अत एव शङ्कराचार्याः अपि लिखन्ति प्रश्नबीजं प्रतिलभ्य अर्जुन उवाच इति। प्रश्नबीजं प्राप्य तत्र तस्य लिङ्गानि कानि भवन्ति, तस्य कैर्लिङ्गैः किम् आचारः, सः कथं तस्य आचारः कथं वर्तते, अग्रिमकक्षायां वयं दर्शयामः। अत्र कश्चित् संशयः वर्तते वा, प्रश्नः वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य अद्यतनीयम्। तर्हि अत्र स्थापयामः। हरिः ओं तत्सत्।